दशश्लोक्याः अष्टमः श्लोकः। न जाग्रन्न मे स्वप्नको वा सुषुप्तिः न विश्वो न वा तैजसः प्राज्ञको वा अविद्यात्मकत्वात् त्रयाणान्तुरीयः तदेकोऽवशिष्टः शिवः केवलोऽहम्। अस्मिन् मते पदार्थो द्विविधः दृक् दृश्यं च। वेदान्तमते व्यावहारिकदृष्ट्या द्विविधो पदार्थः, न तु पारमार्थिकदृष्ट्या। पारमार्थिकदृष्ट्या तु एकमेव तत्त्वं वर्तते, किन्तु व्यावहारिकदृष्ट्या द्विविधो पदार्थः इत्यभिधीयते। अन्येषां वादिपरिकल्पितानां पदार्थानाम् अत्रैवान्तर्भावात् द्विविधः एव पदार्थः कथं भवितुमर्हति। अन्यैर्वादिभिः अनेके पदार्थाः कल्प्यन्ते, यथा नैयायिकैः षोडशपदार्थाः कल्प्यन्ते, वैशेषिकैः सप्तपदार्थाः कल्प्यन्ते। एवं चेत् द्विविधः एव पदार्थ इति कथं वक्तुं शक्यते इत्याशङ्क्य सिद्धान्ती ब्रूते। अन्येषां वादिपरिकल्पितानां पदार्थानाम् एषु एव अन्तर्भावो भवति, अनयोरेव अन्तर्भावो भवति। प्रायः आत्मभिन्नानां सर्वेषां पदार्थानामपि दृश्ये एव अन्तर्भावः इति वक्तुं शक्यते। तस्मात् द्वावेव पदार्थौ। अत्र दृक्पदार्थः आत्मा पारमार्थिकः एकः सर्वदा एकरूपोऽपि औपाधिकभेदेन त्रिविधः ईश्वरो जीवः साक्षी च इति। तत्र तत्र नाम द्वयोः पदार्थयोः, तयोः द्वयोः पदार्थयोर्मध्ये यः दृक्पदार्थः सः आत्मा स एव पारमार्थिकः। दृक्पदार्थः एव पारमार्थिकः। अन्यः पदार्थः दृश्यरूपः पदार्थः पारमार्थिको न, नाम मिथ्या इत्यभिप्रायः। तदग्रे स्पष्टीभविष्यति। एकः आत्मा एकः एव अन्यैर्वादिभिः अनेके आत्मानः परिकल्प्यन्ते, यथा नैयायिकैः जीवात्मनां नानात्वं कल्प्यते। न तथा अस्मन्मतेऽपि आत्मबहुत्वं कल्प्यते, किन्तु आत्मा एकः एव सर्वदा एकरूपः। अयमात्मा सर्वदा एकरूपस्तिष्ठति।
नाम तस्य कालपरिच्छेदो नास्ति इत्यभिप्रायः। औपाधिकभेदेन त्रिविधः। यद्यपि आत्मा एकः, परमार्थतो एकः, तथापि औपाधिकभेदेन, उपाधिकृतेन भेदेन आत्मा त्रिविधो भवति। ईश्वरो जीवः साक्षी च इति। ईश्वरः जीवः साक्षी च इति आत्मनः औपाधिकत्वं त्रिविधं वर्तते। तत्र कारणीभूताज्ञानोपाधिरीश्वरः। तेषु, तत्र नाम तेषु, तेषु मध्ये, ईश्वरादीनां मध्ये कीदृशः आत्मा ईश्वरः इत्युच्यते इति चेत् कारणीभूताज्ञानोपाधिः ईश्वरः। कारणोपाधि कार्योपाधिरयं जीवो कारणोपाधि ईश्वरः। कार्योपाधिरयं जीवः कारणोपाधिरीश्वरः इति श्रुतिमाश्रित्य इदमभिधीयते। ईश्वरो नाम कारणीभूत अज्ञानोपाधिः। कारणीभूतं यत् अज्ञानं वर्तते, कारणीभूतम् अज्ञानम् इत्यनेन अत्र अव्यक्तं विवक्षितं, माया विवक्षिता। तत् यस्य उपाधिः, कारणीभूतम् अज्ञानं यस्य उपाधिः, तादृशः आत्मा ईश्वरः। कारणीभूतम् अज्ञानं यस्य उपाधिः सः कारणीभूताज्ञानोपाधिः, सः ईश्वरः इत्युच्यते। नाम मायोपहितं चैतन्यं, मायोपहितः आत्मा ईश्वरः। अन्तःकरणतत्संस्कारावच्छिन्नाज्ञानोपहितो जीवः। जीवः कः? अंतःकरणोपहितं चैतन्यं जीवः इति प्रायः उच्यते। किन्तु यदि अंतःकरणोपहितः आत्मा जीवः इत्युच्यते तर्हि सुषुप्तौ अंतःकरणं वर्तते वा? सुषुप्तौ अंतःकरणं नास्ति। किन्तु अंतःकरणस्य संस्कारः सुषुप्तौ अपि वर्तते। यदंतःकरणं जाग्रति अस्माभिरनुभूयते तत् अंतःकरणं सुषुप्तौ न भवति, किन्तु तस्य संस्कारः सुषुप्तौ अप्यस्ति। ततः एव जाग्रत्समये भूयोऽपि तदेव अंतःकरणम् अभिव्यज्यते। तस्मात् यदि अंतःकरणोपहितः आत्मा जीवः इत्युच्यते तर्हि सौषुप्तजीवे, नाम सुषुप्तौ यः जीवो वर्तते, सुषुप्तिम् अनुभवन् यो जीवो वर्तते, तस्मिन् अव्याप्तिः स्यात्।
तादृशस्य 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 दोषस्य वारणार्थम् उच्यते अंतःकरण तत्संस्कारावच्छिन्न अज्ञानोपहितः जीवः इति। नाम जाग्रत्स्वप्नयोः अंतःकरण अवच्छिन्न, नाम अंतःकरणावच्छिन्नम् इति न, अंतःकरण तत्संस्कारावच्छिन्न अज्ञानोपहितः। नाम जाग्रत् समये अज्ञानम् एव कार्यरूपापन्नं वर्तते। अंतःकरणरूपम् अज्ञानम्, नाम अंतःकरणरूपेण परिणतं यदज्ञानं वर्तते तत् जाग्रति स्वप्ने च अस्ति। सुषुप्तौ तस्य संस्कारः, नाम अंतःकरणस्य संस्कारो वर्तते। तस्मात् अंतःकरणावच्छिन्नम् अंतःकरण अवच्छिन्न अज्ञानम्, अंतःकरणावच्छिन्नम् अज्ञानम् जाग्रदवस्थायां वर्तते। नाम अज्ञानं तु सर्वस्यापि उपादानम्, अंतःकरणस्य अंतःकरणात् बहिर्भूतानामपि नामरूपाणाम् अज्ञानम् एव उपादानं वर्तते। तस्मात् सर्वस्यापि उपादानम् अज्ञानम्, सर्वस्यापि जगतः उपादानम् अज्ञानम् इति चेत् सर्वस्मिन्नपि कारणरूपेण अज्ञानं वर्तते इति भवति। यथा स्वर्णकारस्य आपणे विद्यमानानां सर्वेषाम् आभरणानाम् उपादानं स्वर्णम् इति चेत् तत् स्वर्णं सर्वस्मिन्नपि विद्यते। कटके, कुण्डले, चामीकरे सर्वस्मिन्नपि स्वर्णं विद्यते। एवं चेत् मया कीदृशं स्वर्णम् अपेक्षितम् इति वक्तव्यं चेत् मया वक्तव्यं भवति, मया कुण्डलावच्छिन्नं स्वर्णम् अपेक्ष्यते। कुण्डलावच्छिन्नं स्वर्णम् इत्युक्ते किम्? कुण्डले विद्यमानं यत् स्वर्णं, कुण्डले विद्यमानं कुण्डलस्य उपादानभूतं यत् स्वर्णं तत् मह्यं देहि इति कञ्चन अहं वक्तुं शक्नोमि। सर्वं स्वर्णं मा दीयताम्, किन्तु कुण्डलावच्छिन्नं यत् स्वर्णं वर्तते, नाम कुण्डलरूपेण विद्यमानं यत् स्वर्णं तत् मह्यं दीयताम् इति वक्तुं शक्नोमि। तथैव अज्ञानं सर्वस्मिन्नपि कारणरूपेण विद्यते इति चेत् अंतःकरणस्यापि कारणम् अज्ञानम्। तस्मात् तस्मिन् अंतःकरणे अपि अज्ञानं वर्तते कारणरूपेण। तस्मिन् अंतःकरणे कारणरूपेण वर्तमानं यदज्ञानमस्ति तदेव अंतःकरणावच्छिन्नम् अज्ञानम् इत्युच्यते। नाम सर्वत्र वर्तमानम् अज्ञानं न स्वीक्रियते। घटे अपि अज्ञानमस्ति, तदज्ञानम् इदानीं न स्वीक्रियते, किन्तु अंतःकरणे यद् अज्ञानं वर्तते तत् स्वीकृतं भवति। अंतःकरणावच्छिन्नम् अज्ञानं जागृदवस्थायां स्वप्नावस्थायां च वर्तते। सुषुप्त्यवस्थायाम् अंतःकरणावच्छिन्नम् अज्ञानं न तिष्ठति।
तर्हि तत्र जीवः नास्ति इति वक्तुं शक्यते वा? तत्र जीवः नास्ति इति वक्तुं न शक्यते। किन्तु तत्र अन्तःकरणं नास्ति। तस्मात् यदि अन्तःकरणावच्छिन्नाज्ञान विशिष्टं विशिष्टः उपहितः च उपहितः आत्मा जीवः इत्युच्यते चेत् तत्र अव्याप्तिः स्यात्। तस्याः अव्याप्तेः परिहरणार्थम् एतदपि वक्तव्यं भवति। अंतःकरण संस्कारावच्छिन्न अज्ञानोपहितम् इति। नाम सुषुप्तौ अंतःकरणस्य संस्कारः वर्तते। सः संस्कारः कुत्र तिष्ठति? अविद्यायां तिष्ठति। सुषुप्तौ अविद्यात्मकं यत् कारणशरीरम् अनुभूयते तस्मिन् कारणशरीरे अंतःकरणस्य संस्कारस्तिष्ठति। तस्मात् सुषुप्तौ अंतःकरण संस्कारावच्छिन्न अविद्यायां यत् चैतन्यं वर्तते, नाम अंतःकरण संस्कारावच्छिन्न अविद्या उपहितं यत् चैतन्यं वर्तते सः जीवः इति सुषुप्त्यवस्थायां वक्तुं शक्यते। नाम जाग्रत्स्वप्नयोः अंतःकरणावच्छिन्न अज्ञानोपहितः आत्मा जीवः, सुषुप्तौ अंतःकरण संस्कारावच्छिन्नाज्ञानोपहितः आत्मा जीवः। एतदुभयं संयोज्य जीवस्य एकं लक्षणं वक्तुं शक्यते। अंतःकरण तत्संस्कार अवच्छिन्न अज्ञान उपहितो जीवः इति। अंतःकरणावच्छिन्नं वा तत्संस्कारावच्छिन्नं वा यत् अज्ञानं वर्तते, नाम अंतःकरण तत्संस्कार अन्यतरावच्छिन्नः इत्यभिप्रायः। कदाचित् तत् अंतःकरणावच्छिन्नं स्यात्, कदाचित् तत् अंतःकरण संस्कारावच्छिन्नं स्यात्। नाम अंतःकरण तत्संस्कार अन्यतरावच्छिन्न अज्ञान उपहितः यः आत्मा वर्तते सः जीवः एवमुच्यते चेत् सौषुप्तजीवे अव्याप्तिर्न भवति। अन्यथा सौषुप्तजीवे अव्याप्तिः स्यात्। प्रपञ्चितं च अधस्तात् एतत् जीवः कः, ईश्वरः कः इति विविधेषु प्रक्रियाभेदेषु जीवेश्वरयोः व्यवस्था कथं भवति इत्येतत् अधस्तात् प्रपञ्चितं, नाम पूर्वमेव प्रपञ्चितं विस्तरेण प्रपञ्चितं वर्तते, विस्तरेण वर्णितं वर्तते इति अत्र विस्तरो नापेक्षितः। जीवः कः, ईश्वरः कः, जीवेश्वर भेदव्यवस्था कथं सिद्ध्यति इत्येतत् पूर्वमेवास्माभिर्विचारितम्।
अविद्या प्रतिबिंबेश्वर पक्षे बिंब चैतन्यम साक्षी बिंबेश्वर पक्षे तो बिंब प्रतिबिंब मुखानुगत मुखस्वरूपवत् जीवेश्वरानुगत सर्वानुसंधात्र चैतन्यम साक्षी इत्युच्यते। तत्र जीवेश्वरौ वर्णितौ स्तः, किन्तु साक्षी कहाँ इत्येतत् पूर्वं न दृष्टमस्माभिः। तस्मात् तदधुनोच्यते। अविद्या प्रतिबिंबेश्वर पक्षे केषाञ्चिन्मते अविद्यायां प्रतिबिंबितं चैतन्यम् ईश्वरः इत्यस्ति। केषाञ्चिन्मते अविद्यायां नाम मायायां प्रतिबिंबितं चैतन्यम् ईश्वरः। मायायां प्रतिबिंबितं चैतन्यम् ईश्वरः इति केषाञ्चित् पक्षः। तस्मिन् पक्षे बिंबचैतन्यं साक्षी, बिंबचैतन्यं साक्षी, मायायां प्रतिबिंबितं चैतन्यम् ईश्वरः, अंतःकरणेषु प्रतिबिंबितं चैतन्यं जीवः। एवं तेषां प्रक्रियाभेदः वर्तते। तत्र बिंबचैतन्यं साक्षी नाम यत् प्रतिबिंबचैतन्यविलक्षणं बिंबभूतं चैतन्यं तत् साक्षी। बिंबेश्वरपक्षे तु केषाञ्चिदन्येषां नये बिंबचैतन्यम् एव ईश्वरः, न तु प्रतिबिंबचैतन्यम्। जीवः प्रतिबिंबः, बिंबचैतन्यम् ईश्वरः इति केषाञ्चित् अन्येषां मतम्। प्रायः विवरणाचार्याणाम् एवं मतं वर्तते, बिंबचैतन्यम् एव ईश्वरः इति। बिंबेश्वरपक्षे तु बिंबः ईश्वरः इति पक्षे बिंब प्रतिबिंब मुखानुगत मुखस्वरूपवत् यथा दृष्टान्ते एकं बिंबमुखं वर्तते, अपरं दर्पणे विद्यमानं प्रतिबिंबमुखम् अस्ति, किन्तु उभयानुगतम् एकं मुखं वर्तते। बिंब प्रतिबिंब उभयानुगतं मुखं नाम तस्य बिंबत्वम् अपि नास्ति, प्रतिबिंबत्वम् अपि नास्ति, तादृशं मुखम्। नाम यदा दर्पणः पुरतः स्थाप्यते तदा किं भवति? दर्पणानयनात् पूर्वं मम यद् मुखं वर्तते तत्तु केवलं मुखमेव, तत्र बिंबत्वम् अपि नास्ति, प्रतिबिंबत्वम् अपि नास्ति। किन्तु यदा दर्पणमानीतं मम पुरतः स्थापितं तदा किं भवति? मम मुखस्य प्रतिबिंबो भवति। तदानीं किं वदामः? यत् दर्पणे दृश्यमानं मुखं तत् प्रतिबिंबमुखम्। पूर्वमेव विद्यमानं यन्मम मुखमासीत् तत् इदानीं बिंबमुखम् इति नाम प्राप्तवत्। पूर्वं तत् बिंबमुखम् इति प्रसिद्धं नासीत्, पूर्वं तस्य बिंबत्वं नासीत्, किन्तु इदानीं तस्य बिंबत्वं सञ्जातं खलु। नाम इदानीं बिंबमुखम् अस्ति, यद् दर्पणात् बहिरस्ति तद् बिंबमुखम्।
दर्पणस्य अन्तः यद्वर्तते तत् प्रतिबिम्बमुखम्। किन्तु वस्तुगत्या मम मुखस्य बिम्बत्वम् अपि नास्ति। दर्पणस्थमुखस्य प्रतिबिम्बत्वम् अपि नास्ति। तत्तु एकमेव मुखम्, बिम्बप्रतिबिम्बविलक्षणम् एकमेव मुखं वर्तते। तदेव मुखं दर्पणवशात् बिम्बत्वेन प्रतिबिम्बत्वेन च भासते। यत् बिम्बप्रतिबिम्बत्वविलक्षणं मुखं, यद् बिम्बप्रतिबिम्बविलक्षणं मुखं तदेव दर्पणवशात् बिम्बत्वेन प्रतिबिम्बत्वेन च भासते। तस्मात् यत् बिम्बप्रतिबिम्बविलक्षणं किन्तु बिम्बप्रतिबिम्बयोः उभयोरपि अनुगतं मुखं वर्तते। नाम यद् बिम्बप्रतिबिम्बविलक्षणं मुखं तत् बिम्बे अस्ति वा? बिम्बस्यापि तदेव स्वरूपं। प्रतिबिम्बे अस्ति वा? प्रतिबिम्बे अप्यस्ति, प्रतिबिम्बस्यापि तदेव स्वरूपं। नाम बिम्बप्रतिबिम्ब उभयानुगतं बिम्बप्रतिबिम्बविलक्षणं यन्मुखं वर्तते, नाम यस्य बिम्बत्वम् अपि नास्ति प्रतिबिम्बत्वम् अपि नास्ति, तादृशं मुखं तत् केवलमुखम्। तथैव अत्रापि दार्ष्टान्ते अपि किं भवति? एकं बिम्बचैतन्यम्, अपरं प्रतिबिम्बचैतन्यम्। बिम्बचैतन्यम् ईश्वरः, प्रतिबिम्बचैतन्यं जीवः। वस्तुतः यच्चैतन्यं वर्तते तत् न बिम्बचैतन्यं नापि प्रतिबिम्बचैतन्यम्। चैतन्यस्य यद् बिम्बत्वं वा प्रतिबिम्बत्वं वा वर्तते तत्तु उपाध्यपेक्षया एव। उपाध्यपेक्षया एकस्य चैतन्यस्य बिम्बत्वं भवति, अपरस्य चैतन्यस्य प्रतिबिम्बत्वं भवति। किन्तु एतद्वये अपि अनुगतम् एतद्वयविलक्षणं यच्चैतन्यम् अस्ति, यत्र बिम्बत्वम् अपि नास्ति प्रतिबिम्बत्वम् अपि नास्ति, बिम्बप्रतिबिम्बविलक्षणं किन्तु बिम्बप्रतिबिम्ब उभयानुगतं चैतन्यं, तादृशं चैतन्यं साक्षी इत्यभिप्रायः। अविद्या प्रतिबिंबेश्वर पक्षे बिंबचैतन्यं साक्षी, बिंबेश्वर पक्षे तो बिंब प्रतिबिंब मुख अनुगत मुख स्वरूपवत् यथा मुखस्य स्वरूपं बिंबमुखे अप्यस्ति प्रतिबिंबमुखे अप्यस्ति। नाम बिंबस्य मुखस्य स्वरूपं बिंब प्रतिबिंब उभयानुगतं वर्तते। तथैव जीवेश्वरानुगत सर्वानुसन्धातृचैतन्यं, सर्वानुसन्धातृचैतन्यं यच्चैतन्यं सर्वस्य अनुसन्धातृ भवति, सर्वस्य अनुभवितृ भवति, तत् चैतन्यं बिंबस्य प्रतिबिंबस्य उभयस्य च साक्षी भवति। उभयस्य च स्वरूपं भवति, उभयानुगतं भवति। तादृशं चैतन्यं साक्षी इत्युच्यते। नाम यत् बिंबत्व प्रतिबिंबत्वाभ्यां विनिर्मुक्तं सत्
तयोरुभयोरपि स्वरूपभूतं यच्चैतन्यमस्ति तदेव साक्षी इत्युच्यते। तदेव सर्वस्यापि अनुसन्धातृ, सर्वस्यापि प्रकाशकः, प्रकाशकं तदेव चैतन्यं, तस्मात् तत् साक्षी इत्युच्यते। वार्तिककारमते तु ईश्वर एव साक्षीति द्वैविध्यम् एव जीवेश्वर भेदेन दृशः। वार्तिककारमते इति अत्र पाठो वर्तते, किन्तु केषाञ्चित् पुस्तके वाचस्पतिमते इति पाठः स्यात्। कस्यचित् ग्रन्थे अस्ति किं वाचस्पतिमते इति पाठः। व्याख्यानानुसारेण वाचस्पतिमते इति पाठः साधीयान् इति भाति। नारायणी व्याख्यायां वाचस्पतिमते विशेषमाः इत्यस्ति। तस्मात् वाचस्पतिमते इति पाठः साधीयान् इति भाति। वयं वाचस्पतिमते इत्येव स्वीकृत्य पठामः। वाचस्पतिमते तु ईश्वर एव साक्षीति द्वैविध्यम् एव जीवेश्वर भेदेन दृशः। वाचस्पतिमते भामती का कृतां मते ईश्वरः एव साक्षी, तेषां मते ईश्वरः एव साक्षी, ईश्वरात् भिन्नः साक्षी न अपेक्षितः इति द्वैविध्यम् एव। तत्र चैतन्यस्य त्रैविध्यं नास्ति, द्वैविध्यम् एव। अन्येषां मते चैतन्यस्य त्रैविध्यमुच्यते, किन्तु वाचस्पतिमते द्वैविध्यम् एव पर्याप्तं भवति। ईश्वरात् भिन्नस्य साक्षिणः तत्र अपेक्षा नास्ति। जीवेश्वर भेदेन दृशः द्वैविध्यम् एव। दृशः नाम चैतन्यस्य आत्मनः जीवेश्वर भेदेन द्वैविध्यम् एव, नाम द्विविधः एव आत्मा तैरुच्यते, न तु त्रिविधः। तत्र ईश्वरोऽपि त्रिविधः। तत्र नाम तेषु जीवेश्वर साक्षिषु मध्ये ईश्वरः अपि त्रिविधः। कथम् ईश्वरः त्रिविधो भवति? स्वोपाधिभूता विद्या गुणत्रयभेदेन विष्णुब्रह्मरुद्रभेदात् ईश्वरस्य उपाधिभूता या अविद्या वर्तते, उपाधिभूता अविद्या नाम माया, माया त्रिगुणात्मिका भवति। तत्र सत्वगुणः, रजोगुणः, तमोगुणश्च वर्तन्ते। गुणत्रयभेदेन यदि मायायां त्रयो गुणाः सन्ति तर्हि एते त्रयः अपि गुणाः ईश्वरस्य उपाधयो भवन्ति। यदि माया ईश्वरस्य उपाधिः तर्हि मायायां विद्यमानाः त्रयोऽपि गुणाः ईश्वरस्य उपाधयो भवन्ति। नाम यदि शरीरं मम उपाधिः तर्हि शरीरस्य अवयवाः अपि मम उपाधयः एव भवन्ति खलु। तथैव यदि माया ईश्वरस्य उपाधिः तदा मायायां विद्यमानाः त्रयोऽपि गुणाः ईश्वरस्य उपाधयो भवन्ति। एवं चेत् यः
सत्वगुणो सत्वगुणप्राधान्येन सत्वगुणप्राधान्येन स एव ईश्वरः तस्यैव रूपभेदो भवति। उपाध्युपहितः ईश्वरः विष्णुः इत्युच्यते। तमोगुणोपाध्युपहितः रुद्रः इत्युच्यते। रजोगुणोपाध्युपहितः ब्रह्मा इत्युच्यते। एवं भेदः क्रियते। विष्णु ब्रह्मरुद्र भेदात् स्व उपाधिभूत अविद्या गुणत्रय भेदेन नाम गुणत्रय भेदेन ईश्वरस्यापि एवं भेदो भवति। विष्णु ब्रह्म रुद्रः इति भेदो भवति। विष्णुः ब्रह्मा रुद्रः च इति ईश्वरस्य भेदः भवति। अत्र ईश्वराः एते ईश्वराः परस्परं भिन्नाः इति न अभिप्रायः। एकस्यैव ईश्वरस्य एते त्रयः अवान्तरभेदा भवन्ति। कारणीभूतसत्त्वगुणावच्छिन्नो विष्णुः पालयिता। इदानीं सः ईश्वरः कदा विष्णुरुच्यते, कदा शिवः भवति, कदा विष्णुर्भवति इत्येतद् अभिधीयते। कारणीभूतसत्त्वगुणावच्छिन्नो विष्णुः। कारणीभूतसत्त्वगुणम् इत्युक्ते कारणावस्थायां यदज्ञानं वर्तते तस्य यः सत्त्वगुणः नाम कार्ये यः सत्त्वगुणो वर्तते तदवच्छिन्नः इत्युक्ते जीवः अपि विष्णुर्भवेत्। अस्माकम् अन्तःकरणे अपि सत्त्वं वर्तते। केषाञ्चिदन्तःकरणं सत्त्वप्रधानं भवेत्। एवं सति कार्यभूतं यत् सत्त्वं वर्तते तदवच्छिन्नं चैतन्यम् अस्माकम् अपि भवितुमर्हति। किन्तु तद्विलक्षणमिदम् इति द्योतनार्थं कारणीभूत सत्त्वगुणावच्छिन्नः इत्युक्तम्। कारणीभूतं यत् सत्त्वं नाम कार्यभूतं सत्त्वं न, अन्तःकरणे विद्यमानं सत्त्वं न, किन्तु मायायां वर्तमानं यत् सत्त्वं, कारणे मायायां वर्तमानं यत् सत्त्वं तदवच्छिन्नः ईश्वरः आत्मा विष्णुः इत्युच्यते। अयं विष्णुः पालयिता नाम जगतः स्थितिकारणम् इत्यभिप्रायः। कारणीभूत रज उपहितो ब्रह्मा सृष्टा। कारणीभूतं यत् रजः अस्ति नाम कारणीभूत मायायां जगत्कारणे मायायां यद्रजो वर्तते तदवच्छिन्नः आत्मा ब्रह्मा इत्युच्यते। अयं जगतः स्रष्टा भवति। जगत्सर्जने रजसः प्राधान्यमपेक्षितं भवति। नाम सर्जनं नाम विक्षेपः। तत्र विक्षेपः करणीयः। बहु कार्यं वर्तते।
तस्मात् तत्र रजसः प्राधान्यमपेक्षितम् इत्यतः जगत्स्रष्टा जगतः स्रष्टा रजोगुणावच्छिन्नः आत्मा इत्युच्यते। तस्य नाम ब्रह्मा इति। अत्र ब्रह्मा नाम जगतः स्रष्टा रजोगुणावच्छिन्नः आत्मा ईश्वरः एव ब्रह्मा इत्युक्तः। किन्तु प्रायः पुराणेषु अन्यत्र वा हिरण्यगर्भः एव ब्रह्मा इति प्रसिद्धः। यदि हिरण्यगर्भः ब्रह्मा तर्हि ईश्वरः एव ब्रह्मा इति कथं वक्तुं शक्यते? हिरण्यगर्भस्तु जीवः, स न ईश्वरः। हिरण्यगर्भस्तु ईश्वराद् उत्पन्नः प्रथमजः इत्युच्यते। सः कथम् ईश्वरो भवितुमर्हति? अपि च सः कारणीभूत रज उपहितो न भवितुमर्हति। कुतः? हिरण्यगर्भस्य उपाधिस्तु कार्यभूतः। समष्टि सूक्ष्मशरीराभिमानी आत्मा हिरण्यगर्भः इत्यस्माभिः पठ्यते। तस्मात् हिरण्यगर्भस्य उपाधिः कार्यभूतः, न तु कारणं तस्य उपाधिः। किन्तु अत्र ब्रह्मणः उपाधिस्तु कारणभूतः इत्युक्तो वर्तते। कारणभूतं यत् रजः प्रधानं तत् ब्रह्मणः उपाधिः इत्यत्रोक्तम्। तस्मादयम् अत्र उच्यमानः ब्रह्मा हिरण्यगर्भात् भिन्नः इत्यायाति। एवं चेत् कथं समाधानम्? अस्य वाक्यस्य अन्यत्र प्रसिद्धेन हिरण्यगर्भाख्येन ब्रह्मणा सह विरोधो भवति। प्रायः केषाञ्चित् श्रुतिवाक्यानामपि विरोधो भवति। ब्रह्मा देवानां प्रथमः सम्बभूव इत्यस्ति खलु। मुण्डकोपनिषदि तथा वर्तते, ब्रह्मा सम्बभूव इत्यस्ति। ब्रह्मा प्रथमजः इति स्पष्टं तत्र, किन्तु अत्र कारणोपाधिः ब्रह्मा इत्युक्तम्। एवं चेत् श्रुतिवाक्यस्य अनेन सह विरोधो भवति। तस्यैव विरोधस्य समाधानमिदानीं क्रियते। हिरण्यगर्भस्तु महाभूत कारणत्वाभावात् न ब्रह्मा। वस्तुतः हिरण्यगर्भः ब्रह्मा न। कुतः स ब्रह्मा न? महाभूतकारणत्व अभावात्। हिरण्यगर्भः सर्वस्यापि जगतः कारणो न भवति। महाभूतानां कारणत्वं हिरण्यगर्भे नास्ति। हिरण्यगर्भस्य उत्पत्तिरेव महाभूतोत्पत्त्यनन्तरं भवति। आदौ ईश्वरात् आकाशादीनां महाभूतानाम् उत्पत्तिः, तेभ्यः महाभूतेभ्यः मिलितेभ्यः हिरण्यगर्भस्य उपाधेः समष्टि सूक्ष्मशरीरस्य उत्पत्तिर्भवति। एवं हिरण्यगर्भस्य जन्म। ततः परं यत् स्रष्टव्यं तदेव हिरण्यगर्भेन सृज्यते।
तदेव हिरण्यगर्भेण सृज्यते इति चेत् महाभूतानां सृष्टृत्वं हिरण्यगर्भे नास्ति। तस्मात् हिरण्यगर्भः ब्रह्मा इति मुख्यया वृत्त्या वक्तुं न शक्यते। हिरण्यगर्भस्तु महाभूतकारणत्व अभावात् न ब्रह्मा, तथापि स्थूलभूतस्रष्टृत्वात् क्वचित् ब्रह्मा इति उपचर्यते। तथापि यद्यपि वस्तुतः हिरण्यगर्भः ब्रह्मा न भवति, तथापि स्थूलभूतस्रष्टृत्वात् हिरण्यगर्भः स्थूलभूतानां स्रष्टा भवति। आदौ सूक्ष्मभूतानां सृष्टिः, ततः पश्चात् हिरण्यगर्भस्य उत्पत्तिः, ततः परं यानि स्थूलभूतानि स्रष्टव्यानि तानि पंचीकरणद्वारा हिरण्यगर्भेण सृज्यन्ते। हिरण्यगर्भेण सृज्यन्ते इति हिरण्यगर्भस्य स्थूलभूतानां सृष्टृत्वं वर्तते। स्थूलभूतानां स्थूलप्रपञ्चस्य च सृष्टृत्वं हिरण्यगर्भस्य वक्तुं शक्यते। तदेव अपेक्ष्य मुण्डकेऽप्यभिहितं विश्वस्य कर्ता इति। विश्वस्य कर्ता इत्युक्ते सर्वस्यापि कर्ता इति न वक्तुं शक्यते। सूक्ष्मभूतानां सृष्टृत्वं हिरण्यगर्भे नास्ति, तस्मात् सर्वस्यापि कर्ता न भवति। किन्तु सूक्ष्मोत्पत्त्यनन्तरं यस्य स्थूलभूतानां स्थूलप्रपञ्चस्य च उत्पत्तिः हिरण्यगर्भेण क्रियते। तस्मात् हिरण्यगर्भः विश्वस्य कर्ता इत्युच्यते। तस्य स्थूलभूतस्रष्टृत्वात् भूतस्रष्टृत्वसामान्येन क्वचित् ब्रह्मा इति उपचर्यते। ब्रह्मा इति उपचारमात्रम्। उपचारः इत्युक्ते गौणः प्रयोगः। गौणीवृत्त्या ब्रह्मा इत्युच्यते। यथा कश्चन राज्ञः सेवकः अपि केनचित् साम्येन राजा इत्युपचर्यते। वस्तुतः न स राजा, किन्तु राज्ञः सेवकत्वात् तस्मिन् राजशब्दप्रयोगो दृश्यते। तथैव हिरण्यगर्भस्यापि सृष्टृत्वात्, नाम जगतः एकदेशस्य सृष्टृत्वं हिरण्यगर्भस्याप्यस्ति इत्यतः सृष्टृत्वसामान्यात् तस्मिन्नपि ब्रह्मा इति ब्रह्मशब्दस्य उपचारो भवति। तस्मात् वस्तुगत्या ब्रह्मा इत्युक्ते जगतः सृष्टृभूतः ईश्वरः।
हिरण्यगर्भः गौण्यावृत्त्या ब्रह्मा इत्युच्यते। कारणीभूततम उपहितो रुद्रः संहर्ता। कारणीभूततम उपहितः नाम तमोगुणप्रधान मायोपहितः रुद्रः रुद्रः इत्युच्यते। सः संहर्ता जगतः संहर्ता भवति, प्रलयस्य कर्ता भवति। एवञ्च एकस्यैव चतुर्भुज चतुर्मुख पंचमुखाद्याः पुमाकाराः श्रीभारती भवान्याद्याश्च स्त्र्याकाराः अन्ये च मत्स्यकूर्मादयः अनन्तावताराः लीलया एव आविर्भवन्ति भक्तानुग्रहार्थम् इत्यवधेयम्। एवं यथा एकस्यैव त्रैविध्यं भवति उपाधिहेतोः, तथैव तस्यैव एकस्य ईश्वरस्य अनेके आकाराः भवन्ति। अनेकानि रूपाणि भवन्ति। चतुर्भुज रूपं भवति, यथा विष्णोः रूपं। चतुर्मुख ब्रह्मणः रूपं चतुर्मुखम्। पंचमुख रुद्रस्य पंचमुखानि सन्ति। चतुर्भुज चतुर्मुख पंचमुखाद्याः आद्याः नाम अन्येपि आकाराः भवितुमर्हन्ति। यथा गणेशस्य आकारः गणेशः, दत्तात्रेयः, दत्तात्रेयस्तु अवतारे भवति, अवतारः भवति। पुमाकाराः, एतादृशाः पुमाकाराः तस्यैव ईश्वरस्य भवितुमर्हन्ति। न केवलं पुमाकाराः पुरुषाकाराः, किन्तु स्त्र्याकारः अपि तस्यैव ईश्वरस्य भवति। श्रीभारती, श्री नाम लक्ष्मीः, श्रीः। भारती, भारती नाम सरस्वती। भवानी, भवानी नाम पार्वती। आद्याश्च स्त्र्याकाराः, एतादृशाः स्त्र्याकाराः अपि तस्यैव एकस्य एव ईश्वरस्य भवितुमर्हन्ति। अन्ये च मत्स्यकूर्मादयः अनन्तावताराः, अन्ये अवताराः अपि भवन्ति। मत्स्यकूर्मादयः, मत्स्यावतारः, कूर्मावतारः इति न केवलं पुरुषस्य स्त्रियश्च आकाराः, किन्तु जन्तूनामप्याकारः ईश्वरेण प्राप्यन्ते। लीलया एव आविर्भवन्ति। लीलया एव नाम अनायासेन एव ईश्वरस्य
एतेषाम् आकाराणां प्राप्त्यर्थम् ईश्वरस्य यत्नो नापेक्षितः। स्वमायाम् आश्रित्य स्वमायाम् अवष्टभ्य लीलया एव अनायासेन एव ईश्वरः एतान् आकारान् भजते। आविर्भवन्ति, एते आकाराः आविर्भवन्ति। कस्मात् कारणात् आविर्भवन्ति? कस्मै प्रयोजनाय आविर्भवन्ति? भक्तानुग्रहार्थम्। भक्तानाम् अनुग्रहार्थम् ईश्वरः स्वयमेव एतान् रूपान् धृत्वा भक्तानां पुरतः प्रत्यक्षो भवति इत्यवधेयम्। एवं ज्ञातव्यम्, अवगन्तव्यम्। नाम रूपभेदाः भवेयुः, किन्तु ईश्वरः एकः एव। स एव ईश्वरः ब्रह्मणः, विष्णोः, शिवस्य, देवीनाम्, अन्येषाम् अवताराणां च आकारं बिभर्ति इत्येतत् निर्णेयम् इत्यभिप्रायः। चिन्मयस्याद्वितीयस्य निष्कलस्याशरीरिणः उपासकानां कार्यार्थं ब्रह्मणो रूपकल्पना। अत्र प्रमाणमप्युच्यते। स एव ईश्वरः अनेकानि रूपाणि बिभर्ति इत्यत्र प्रमाणमप्यभिधीयते। चिन्मयस्य अद्वितीयस्य निष्कलस्य, वस्तुतः ईश्वरः चिन्मयः, चित्स्वरूपः, अद्वितीयः, निष्कलः नाम निरवयवः इत्यभिप्रायः। अशरीरिणः, तस्य स्वीयं किमपि शरीरं नास्ति, तथापि उपासकानां कार्यार्थम्, उपासकानां भक्तानाम् अनुग्रहार्थं, प्रयोजनार्थं ब्रह्मणः रूपकल्पना भवति। ब्रह्म परमात्मा रूपाणि कल्पयति। एवं ईश्वरस्य त्रैविध्यं व्याख्यातम्। इतः परं जीवस्यापि त्रैविध्यमभिधीयते। इदानीं स्थापनीयम्। अपरस्मिन्नवसरे पश्यामः। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ।